श्रीगणेशाय नमः श्रीसरस्वत्याय नमः श्रीपादवल्लभनरसिंहसरस्वतीश्रीगुरुदत्तात्रेयाय नमः दत्तात्रेयं महात्मनं वरदं भक्तवत्सलं प्रपन्नातिहरं वन्दे स्मतृगामि सनोवतु दीनबन्धुं कृपासिन्धुं सर्वकारणकारणं सर्वरक्षाकरं वन्दे स्मतृगामि सनोवतु शरणागतदीनार्त परित्राणपरायणं नारायणं विभुं वन्दे स्मतृगामि सनोवतु सर्वानर्दहरं देवं सर्वमङ्गलमङ्गलं सर्वक्लेशहरं वन्दे स्मतृगामि सनोवतु ब्रह्मण्यं धर्मतत्त्वज्ञं भक्तकीर्तिविवर्धनं भक्ताभीष्टप्रदं वन्दे स्मतृगामि सनोवतु शोषणं पापपङ्कस्य दीपनं ज्ञानतेजसः तापप्रशमनं वन्दे स्मतृगामि सणोवतु सर्वरोगप्रशमनं सर्वपीडनिवारणं विपदुद्धरणं वन्दे स्मत्रुगामि सणोवतु जन्मसंसारबन्धग्नं स्वरूपानन्ददायकं निःश्रेयसपदं वन्दे स्मतृगामिषणो वतु जयलाभयसकाम धातुर्दत्तस्वयस्तवं भोगमोक्षप्रदसीमं प्रपटेत् सुकृती भवेत् इति श्रीदत्तस्तवम्